नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः स्वाहा। आदित्यात्मने श्रीरुद्राय इदं नमः। अनेन एकादशवारः रुद्रभवनेन भगवान् सर्वात्मनः सर्वं श्री परमेश्वरात्मनमस्तु। परमेश्वरस्य प्रीणातु अदितेन्ममगुस्थाः हनुमतेन्ममगुस्थाः सरस्वतेन्ममगुस्थाः देवसवितः प्रासावीः। अनेन यस्य स्मृत्यादनामोक्त्य तपो होमक्रियादिषु न्यूनं सम्पूर्णतमय्यादिसज्जो वन्देतमच्युतं मंत्रहीनं क्रियाहीनं भक्तिहीनं हुताशना यद्धुतन्तमयादेव परिपूर्णं तथस्तुते। अनेन मण्डलदिनदीक्षाकर्मणि प्रतिदिवसे एकादशवार रुद्रहवनयागाख्ये कर्मणि 26 दिवसे प्रातःकालः एकादशवार रुद्रहवनेन भगवान् सर्वात्मसमं श्री परमेश्वरार्पणमस्तु। परमेश्वरस्तुतीनातु यजमानस्य कुटुम्बानां सबान्धवानां श्रीगंगा भ्रमराम्बासमेत मल्लेश्वर स्वामी देवता संपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु। श्री मल्ली देवतेना समेतः सुब्रह्मण्येश्वर स्वामी देवता संपूर्ण अनुग्रह प्रसाद फलसिद्धिद्वारा सकल देहा आरोग्यता सिद्धिरस्तु। सत्याः एताः आशिषः सन्तु सत्याः सन्तु यजमानस्य कामाः रोचनो रोचमानः शोभनः शोभमानः कल्याणः। हरिः ओम्।